श्रीपुरुषसूक्तम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो कृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतम् यश्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोच्छायागोश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य अमृतम् दिवे त्रिपादोर्ध्ववदैः पुरुषः पादोऽस्येह भवात्मनः ततो विश्वन्यक्रामत् सहसनासने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अश्चरिष्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन् परिथयः 37 समिधः कृताः देवा यज्ञम् तन्वानाः अबद्धम् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्ताम् साध्यार्षयस्तये तस्माज्जज्ञाः सर्वतः संवृतम् बुषदाज्यम् वसो गुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्माज्जज्ञाः सर्वतः अचः सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्मात् अजस्तस्मादजायत तस्मादस्व अजायन्त एके चोभयादतः गावोः जज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यददुः कतिधा व्यकल्पयन् मुखम् किमस्य कौ बाहु कावोरोपादावुच्येते ब्राह्मणो अस्य मुखमासेत् बाहो राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् श्रेष्णो जो समवर्तत पद्भ्याम् भूमिर्दिशस्तोत्रात् धालोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रविदश्चतस्रः तमेवम् विद्वानमृतैः भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सजन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्भ्यः सम्भूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टावितद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृतैः भवते नान्यः पन्था विद्यतेनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति भेदसः यो देवेभ्य आतपते यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीष्टरे लक्ष्मीश्च पत्नोः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनो व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो कृत्वा
अत्यधिष्टद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतम् यश्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोच्छायागोश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य अमृतम् दिवे त्रिपादोर्ध्ववदैः पुरुषः पादोऽस्येह भवात्मनः ततो विश्वन्यक्रामतो सहसनासने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अश्चरिश्चत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा इज्जज्ञमतन्वता वसन्तोऽस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन् परिथयः 3 समिधः कृताः देवा इज्जज्ञम् तन्वानाः अबद्धम् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयस्त्रये तस्माज्जज्ञाः सर्वतः संवृतम् बुषदाज्यम् वसो गुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्माज्जज्ञाः सर्वतः अचः सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्मात् अजस्तस्मादजायत तस्मादस्व अजायन्त एके चोभयादतः यावोह जज्ञरे तस्माज्जाता अजावयः यत्पुरुषम् यददुः कतिधा व्यकल्पयन् मुखम् किमस्य कौ बाहु का भोरोपादावुच्येते ब्राह्मणो अस्य मुखमासेत् बाहो राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुम् सोद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् श्रेष्णोजो समवर्तत पद्भ्याम् भूमिर्दिशस्तोत्रात् धालोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रविदश्च तस्रः तमेवम् विद्वानमृतैः भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सजन्ते यत्र पूर्वे साच्छा सन्ति देवाः अभ्यः सम्भूत पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टावितद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृतैः भवते नान्यः पन्था विद्यतेनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति भेदसः यो देवेभ्य आतपदे यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे रेष्टरे लक्ष्मीश्च पत्नो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनो व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण ॐ शान्तिः शान्तिः शान्तिः।